शैलाधिप एव दैवतं नः वृषभाद्रीश्वर एव दैवतं नः मणिशैलाधिप एव दैवतं नः भगवान् वेङ्कट एव दैवतं नः श्रीनिवासः परदैवतं नः श्रीनिवासः परमन्धरं नः श्रीनिवासः कुलदैवतं नः श्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिगे भूतकारुण्यलक्ष्मीः खड्वाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः वयतु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमादीर्घाच्छोभामानं महीयते धान्यं धनं वशं बहुपुत्रलाभं शतं वत्सरं दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधये